श्री श्री उत्तरेश स्तुति पंचकम। श्रीपर्णपूर्णवपुसंसितभस्मगात्रं श्रीशैलजार्चितपदं विबुधैकलक्ष्यं श्रीशङ्करं शशधरं कृतशेषहारं श्री उत्तरेशमनिशं शिरसा नमामि। आद्यन्तमध्यरहितं तपसाधिगम्यं योगाधिरूढपुरुषं प्रणवं दधानं कपालिनं तापहरं त्रिपुरान्तकं तं श्री उत्तरेशमनिशं शिरसा नमामि। सूर्याग्निचन्द्रनयनं नयनाभिरामं गङ्गाधरं स्मरहरं परमात्मरूपं मृत्युञ्जयं पशुपतिं शिवमुग्रमीशं श्री उत्तरेशमनिशं शिरसा नमामि। कैलासकान्तममलं पुरुषं महान्तं योगप्रभाप्रमुदितं विलसत्त्रिनेत्रं जन्मार्जिताघहरकं विदुषां वरेण्यं श्री उत्तरेशमनिशं शिरसा नमामि। त्रैलोक्यनाथ परमं तपसानुरक्तं देवाधिदेवमनघं विभवात् विरक्तं भक्तार्तिरोगहरकं धृतलिङ्गरूपं श्री उत्तरेशमनिशं शिरसा नमामि। ॐ नमः शिवाय च नमः शिवाय।